ఓం శ్రీమాత్రే నమః. ఉమాసహస్రం అష్టాదశస్తబకః. ధున్వంత్యస్తిమిరతతిం హరిత్తటీనాం ధిన్వంత్యః పురమథనస్య లోచనాని స్కందాంబాహసితరుచో హరంతు మోహం సాంద్రం మే హృదయగతం ప్రసహ్య సద్యః అన్వానా వినతహితం విరోధివర్గం ధున్వానాభుతజనమోదమాదధానా సామ్రాజ్ఞీ త్రిదివధరా రసాతలానాం రుద్రాణి భణతు శివాని మత్కులస్య యోంబత్వాం హృది విదధత్తటిత్ప్రకాశాం పీయూషద్యుతిమదహృన్ముఖారవిందాం అన్యత్తు స్మృతిపథతో ధునోతి సర్వం కామారిః సుదతి న తస్య భువ్యసాధ్యం కాలభ్రద్యుతిమసమానవీర్యసారాం శక్త్యుర్మి భ్రమకరశుక్లఘోరదంష్ట్రాం యో ధీరో మనసి దధాతి భర్గపత్నిత్వామస్య ప్రభవతి సంగరేషు శస్త్రం యః ప్రాజ్ఞస్తరుణదివాకరోజ్వలాంగీం తన్వంగీ త్రిపురజితో విచింతయే త్వాం తస్యాజ్ఞం దదతి శిరస్సు పుల్లజాజీ మాలాం వా ధరణిజుషో వశే భవంతః योराकाशशधरकान्तिसारशुभ्रां बिभ्राणां करकमलेन पुस्तकं त्वां भूतेशं प्रभुमस्कृत्प्रबोधयन्ति ध्यायेद्वाग्भवति वशस्य नाकदूती जानीमो भगवति भक्तचित्तवृत्ते स्तुल्यं त्वं सपदि दधासि रूपमग्र्यं प्रश्नोऽयं भवति न गाधिनाथ कन्ये रूपं ते मदयति कीदृशं स्मरारिं चारुस्यादलमिति वक्तुमम्ब शक्यं रूपं ते न वदति कोऽपि कीदृशं वा सम्मोहं परमुपयान्ति कान्तिभाण्डे कामारेरपि नयनानि यत्र दृष्टे सङ्कल्पे किमु तव भूषणान्यभूवन् शिल्पीन्द्रः किमु विदधुर्यथात्र लोके तत्स्वर्णं भगवति कीदृशं मणीनां किं रूपं भवति च तत्र योजितानां यान्यङ्गान्यखिलमनोज्ञसारभूतान्येतेषामपि किमु भूषणैरुमेते आहोस्विल्ललिततमानि भान्ति भूयो भूषाभिर्विकृततमाभिरप्यमूनि मुक्ताभिर्भवति तवाम्ब किन्नु हारः पीयूषद्युतिकरसारनिर्मलाभिः मुण्डैर्व्राघलगलशब्दमाददद्भिः सङ्घर्षात् त्रिभुवनसार्वभौमभामे वस्त्रं स्याद्यदि तव सर्वशास्त्रगम्ये कार्पासं दिवि च तदुद्भवोऽनुमेयः क्षोमं चेद्भगवति तस्य हेतुभूताः कीटासुर्गगनजगत्यपीतवाच्यं रुद्रस्य प्रियदयितेऽथवासुरद्रुर्भूषाणां मणिकनकप्रकल्पितानां वस्त्राणामपि मनसे परं हितानां कामन्ते भवति समर्पकः समर्थः सुस्कन्धो बहुविटपः प्रवालशोभी सम्पुल्लप्रसवसुगन्धवासिताशः वृक्षः किं भगवति कल्पनामकोऽयं सङ्कल्पः किमु तव कोऽपि देवि सत्यः सङ्कल्पान्न भवति कल्पपादपोऽन्यः स्वर्धोङ्घ्रि पुनरितारणकुण्डलिन्यः यः कुर्याद्वयमिदमुग्धतात्मवीर्यं कारुण्यात्तव भुवि चास्य नाकभाग्यम् आपीनं भवति सहस्रपत्रकञ्जं वत्सोऽस्यः पटुतरमूलकुण्डवह्निः दोग्धात्मा दहरसरोरुहोपविष्टो नूनं स्यात् सुरसुरभेस्तनूषु दोहः दोग्ध्र्यास्ते भगवति दोहनेन लब्धं वत्साग्निप्रथमनिपानसद्रवायाः दुग्धं स्वाद्वमृतमयं पिबन्ममात्मा सन्तृप्तो न भवति दुर्भरोऽस्य कुक्षिः वत्सोऽग्निः पिबति दृढाङ्घ्रिरम्ब पश्चादाश्रान्तं पिबति दुहन् पुरोऽन्तरात्मा वृद्धिं च व्रजति पयः प्रतिप्रद्रोहं
दोग्ध्रस्ते द्रव इह कुण्डलिन्यपारः सोमस्य द्रवमिममांहुरम्ब केचित् दुग्धाब्धैर्मृतरसं गदन्ति केऽपि बाष्पं केऽप्यभिदधेतु कौलकुण्डं पीनोध्रस्रवमितरे भणन्ति धेनोः मूले त्वं जलदलनप्रकाशरूपा वीणायां प्रबलमहो मदोष्मरूपा शीर्षेब्जा सततगलद्रसस्वरूपा भ्रूमध्ये भवसि लसत्तटिस्वरूपा हर्ते चेदवतरसीह पुण्डरीके छायावत्सकलमपि प्रपश्यसि त्वम् आरूढा दशशतपत्रमद्रिपुत्री स्याच्चेत्त्वं भणसि जगत्सुधासमुद्रम् नेत्राभ्यां सरसिरुहच्छदायताभ्यां वक्त्रेणाप्रिविमलहासभासुरेण प्रत्यक्षा मम मनसः पुरः पुरन्द्रे कामारिः परिणतमस्मदीयभाग्यम् पुण्यानां परिणितिरेव भूतभर्तुः सिद्धानां बलनिधिरेव कोऽपि गूढः भक्तानां दृढतरिरेव शोकसिन्धौ मग्नानां मम जननी महेन्द्रपुत्री उद्धर्तुं विनतजनं विषादगर्तात् संस्कर्तुं भुवनहिताय योगयुक्तं संहर्तुं खलकुलमुद्धतं च दर्पात् भर्गस्य प्रियतरुणी सदा सदीक्षा पृथ्वीकां मधुरतया सुधां महिम्ना गाम्भीर्यात् सुरतटिनीं च निर्जयन्ती शर्वाणि चरितपरा प्रहर्षिणीनां श्रेणीयं जयतु गणेश्वरेण बद्धा इति श्रीभगवान् महर्षिरमणस्तेवासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे अष्टादशस्तबकः समाप्तः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ उमायै नमः। ॐ श्रीमात्रे नमः। जय कामाक्षी।